ನಾರಾಯಣ ಅಖಿಲ ಗುರು ಭಗವನ್ ನಮಸ್ತೆ. ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ಹಲಧರ ಸಖೋ ದೇವ ಹಲಧರ ಸಖೋ ದೇವ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಹಲಧರ ಸಖೋ ದೇವ ಹಲಧರ ಸಖೋ ದೇವ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ವತ್ಸಾನುಪಾಲನಲೋನುಪಃ ಹಲಧರ ಸಖೋ ದೇವ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಹಲಧರ ಸಖೋ ದೇವ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ತರಳ ಮಧುಕೃತ್ ವೃಂದೇ ವೃಂದಾವನೇಥ ಮನೋಹರೇ ಪಶು ಪಶಿಶುಭಿ ಸಾಕಂ ವತ್ಸಾನುಪಾಲನಲೋಲುಪಃ ಹಲಧರ ಸಖೋ ದೇವ ಶ್ರೀಮನ್ ವಿಚೇರಿತ ಧಾರಯನ್ ಗವಲ ಮುರಳೀ ವೇತ್ರಂ ನೇತ್ರಾಭಿರಾಮತನುದ್ಯುತಿಃ ವಿಹಿತ ಜಗತೀ ರಕ್ಷಂ ವಿಹಿತ ಜಗತೀ ರಕ್ಷಂ ಲಕ್ಷ್ಮೀಕರಾಂಬುಜಲಾಲಿತಂ ಲಕ್ಷ್ಮೀಕರಾಂಬುಜಲಾಲಿತಂ ವಿಹಿತ ಜಗತೀ ರಕ್ಷಂ ವಿಹಿತ ಜಗತೀ ರಕ್ಷಂ ಲಕ್ಷ್ಮೀಕರಾಂಬುಜಲಾಲಿತಂ ಲಕ್ಷ್ಮೀಕರಾಂಬುಜಲಾಲಿತಂ ದದತಿ ಚರಣದ್ವಂದ್ವಂ ದದತಿ ಚರಣದ್ವಂದ್ವಂ ವೃಂದಾವನೆ ತ್ವಯಿ ಪಾವನೆ ವೃಂದಾವನೆ ತ್ವಯಿ ಪಾವನೆ ದದತಿ ಚರಣದ್ವಂದ್ವಂ ದದತಿ ಚರಣದ್ವಂದ್ವಂ ವೃಂದಾವನೆ ತ್ವಯಿ ಪಾವನೆ ವೃಂದಾವನೆ ತ್ವಯಿ ಪಾವನೆ ಕಿಮಿವ ನ ಬಭೌ ಸಂಪತ್ ಕಿಮಿವ ನ ಬಭೌ ಸಂಪತ್ ಸಂಪೂರಿತಂ ತರುವಲ್ಲರಿ ಸಂಪೂರಿತಂ ತರುವಲ್ಲರಿ ಕಿಮಿವ ನ ಬಭೌ ಸಂಪತ್ ಕಿಮಿವ ನ ಬಭೌ ಸಂಪತ್ ಸಂಪೂರಿತಂ ತರುವಲ್ಲರಿ ಸಂಪೂರಿತಂ ತರುವಲ್ಲರಿ ಸಲಿಲ ಧರಣಿ ಗೋತ್ರ ಸಲಿಲ ಧರಣಿ ಗೋತ್ರ ಕ್ಷೇತ್ರಾಧಿಕಂ ಕಮಲಾಪತೇ
क्षेत्रादिकं कमलापते सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विहित जगदीरक्षं लक्ष्मीकराम्बुजलालितम् ददति चरणद्वन्द्वम् वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विहित जगदीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्ता रान्ते समीरणशीतले विलसदुलपे कान्ता रान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सकम् ललितमुरलीनाद सञ्चारयन् खलु वात्सकम् वचनदिवसे दैत्यम् वत्साकृतिं त्वमुदैक्षथाः वचनदिवसे दैत्यम् वत्साकृतिं त्वमुदैक्षथाः विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सकम् वचनदिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः विलसदुलभे कान्ता रान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सकम् वचनदिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभस विलसत्पुच्छम् रभस विलसत्
उच्चम् विच्छायतोऽस्य विलोकयन् विच्छायतोऽस्य विलोकयन् रभस विलसत् पुच्छम् रभस विलसत् पुच्छम् विच्छायतोऽस्य विलोकयन् विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धम् किमपि वलितस्कन्धम् रन्ध्रप्रतीक्षमुदीक्षितम् रन्ध्रप्रतीक्षमुदीक्षितम् किमपि वलितस्कन्धम् किमपि वलितस्कन्धम् रन्ध्रप्रतीक्षमुदीक्षितम् रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रद् चरणे बिभ्रामयन्मुहुरुच्चकैः बिभ्रामयन्मुहुरुच्चकैः तमथ चरणे बिभ्रद् तमथ चरणे बिभ्रद् बिभ्रामयन्मुहुरुच्चकैः बिभ्रामयन्मुहुरुच्चकैः उवच नमः वृक्षे उवच नमः वृक्षे चिक्षेपित क्षतजीवितम् चिक्षेपित क्षतजीवितम् उवच नमः वृक्षे उवच नमः वृक्षे चिक्षेपित क्षतजीवितम् चिक्षेपित क्षतजीवितम् रभस विलसत् पुच्छम् विच्छायतोऽस्य विलोकयन् रभस विलसत् पुच्छम् विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धम् रन्ध्रप्रतीक्षमुदीक्षितम् किमपि वलितस्कन्धम् रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रत् बिभ्रामयन्मुहुरुच्चकैः तमथ चरणे बिभ्रत् बिभ्रामयन्मुहुरुच्चकैः उवच नमः वृक्षे चिक्षेपित क्षतजीवितम् उवच नमः वृक्षे चिक्षेपित क्षतजीवितम् रभस विलसत् पुच्छम् विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धम् रन्ध्रप्रतीक्षमुदीक्षितम् तमदचरणे बिभ्रत् बिभ्रामयन्मुहुरुच्चकैः कुहच नमः वृक्षे चिक्षेपित क्षतजीवितम् निपतति महादैत्ये निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् जात्या दुरात्मनि तत्क्षणम् निपतति महादैत्ये निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् जात्या दुरात्मनि तत्क्षणम् निपतन जवक्षुण्ण निपतन शोणीरुह क्षतकानने शोणीरुह क्षतकानने निपतन जवक्षुण्ण निपतन जवक्षुण्ण शोणीरुह क्षतकानने शोणीरुह क्षतकानने दिवि परिमिलत् बृन्दाः दिवि परिमिलत् बृन्दाः वृन्दारका कुसुमोत्करैः वृन्दारका कुसुमोत्करैः दिवि परिमिलत् बृन्दाः दिवि परिमिलत् बृन्दाः वृन्दारका कुसुमोत्करैः वृन्दारका कुसुमोत्करैः शिरसि भवतो हर्षात् शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे वर्षन्ति नाम तदा हरे शिर
shirasi bhavato harshat shirasi bhavato harshat vashanti namatada hare vashanti namatada hare nipatati mahadaitye jatya duratmani takshanam nipatati mahadaitye jatya duratmani takshanam nipatana javakshunna shoniruhakshatakanane nipatana javakshunna shoniruhakshatakanane divi parimilad vrinda vrindaraka kusumotkaraihi divi parimilad vrinda vrindaraka kusumotkaraihi shirasi bhavato harshat vashanti namatada hare shirasi bhavato harshat vashanti namatada hare nipatati mahadaitye jatya duratmani takshanam nipatana javakshunna shoniruhakshatakanane divi parimilad vrinda vrindaraka kusumotkaraihi shirasi bhavato harshat vashanti namatada hare surabhilatamamurdhan yurdhvam kutak kusumavali yurdhvam kutak kusumavali surabhilatamamurdhan yurdhvam kutak kusumavali yurdhvam kutak kusumavali nipatati tavetyuk nipatati tavetyuktaha valai sahela mudairayaha nipatati tavetyuktaha nipatati tavetyuktaha valai sahela mudairayaha valai sahela mudairayaha jhatiti danujakshepe jhatiti danujakshepe nodhvam gatastarumandalat nodhvam gatastarumandalat jhatiti danujakshepe jhatiti danujakshepe nodhvam gatastarumandalat nodhvam gatastarumandalat kusumanikarasoyam noonam sameti shanairiti noonam sameti shanairiti kusumanikarasoyam noonam sameti shanairiti noonam sameti shanairiti surabhilatamamurdhan yurdhvam kutak kusumavali surabhilatamamurdhan yurdhvam kutak kusumavali nipatati tavetyuk balai sahela mudairayaha nipatati tavetyukta balai sahela mudairayaha jhatiti danujakshepe nodhvam gatastarumandalat jhatiti danujakshepe nodhvam gatastarumandalat kusumanikarasoyam noonam sameti shanai kusumanikarasoyam noonam sameti shanairiti surabhilatamamurdhan yurdhvam kutak kusumavali nipatati tavetyukta balai sahela mudairayaha jhatiti danujakshepe noordhvam gatastarumandalat kusumanikarasoyam noonam sameti shanairiti
वचन दिवसे भूयो वचन दिवसे भूयो भूयस्तरे परुषातपे भूयस्तरे परुषातपे वचन दिवसे भूयो वचन दिवसे भूयो भूयस्तरे परुषातपे भूयस्तरे परुषातपे तपनतनया पाथः तपनतनया पाथः पातुं गता भवदादयः पातुं गता भवदादयः तपनतनया पाथः तपनतनया पाथः पातुं गता भवदादयः पातुं गता भवदादयः चलित गरुतं प्रेक्षा चलित गरुतं प्रेक्षा मासुर्बकं खलु विस्मृतम् मासुर्बकं खलु विस्मृतम् चलित गरुतं प्रेक्षा चलित गरुतं प्रेक्षा मासुर्बकं खलु विस्मृतम् मासुर्बकं खलु विस्मृतम् क्षितिधर गरुच्छेदे क्षितिधर गरुच्छेदे कैलास शैलमिवा परम् कैलास शैलमिवा परम् क्षितिधर गरुच्छेदे क्षितिधर गरुच्छेदे कैलास शैलमिवा परम् कैलास शैलमिवा परम् वचन दिवसे भूयो भूयस्तरे परुषातपे वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथ पातुं गता भवदादयः तपनतनया पाथ पातुं गता भवदादयः चलितगरुतं प्रेक्षा मासुर्बकं खलु विस्मृतम् चलितगरुतं प्रेक्षा मासुर्बकं खलु विस्मृतम् क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथ पातुं गता भवदादयः चलितगरुतं प्रेक्षा मासुर्बकं खलु विस्मृतम् क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् बिभति सलिलं गोप बिभति सलिलं गोप भ्राते भवन्तमभिद्रुतः भ्राते भवन्तमभिद्रुतः बिभति सलिलं गोप बिभति सलिलं गोप भ्राते भवन्तमभिद्रुतः भ्राते भवन्तमभिद्रुतः सकिल निगिलन्नग्नि सकिल निगिलन्नग्नि प्रख्यं पुनर्द्रुतमुद्वमन् प्रख्यं पुनर्द्रुतमुद्वमन् सकिल निगिलन्नग्नि सकिल निगिलन्नग्नि प्रख्यं पुनर्द्रुतमुद्वमन् प्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्याः दलयितुमगात्रोट्याः कोट्या तदा शुभवान् विभो कोट्या तदा शुभवान् विभो दलयितुमगात्रोट्याः दलयितुमगात्रोट्याः कोट्या तदा शुभवान् विभो कोट्या तदा शुभवान् विभो खलजन विदाचुञ्चुः खलजन विदाचुञ्चुः चञ्चु प्रगृह्य ददारतम् चञ्चु प्रगृह्य ददारतम् खलजन विदाचुञ्चुः खलजन विदाचुञ्चुः चञ्चु प्रगृह्य ददारतम् चञ्चु प्रगृह्य ददारतम्
bibati salilam gopa vrate bhavantam abhidrutaha bibati salilam gopa vrate bhavantam abhidrutaha sakila nigilan agni prakhyam punadrutamudvaman sakila nigilan agni prakhyam punadrutamudvaman dalayitu maga trotya kotya tada shubhavan vidho dalayitu maga trotya kotya tada shubhavan vidho halajana bhida chunchuhu chanchu pragrihya dadaratam halajana bhida chunchuhu chanchu pragrihya dadaratam bibhati salilam gopa vrate bhavantam abhidrutaha sakila nikilan agni prakhyam punadrutamudvaman dalayitu maga trotya kotya tada shubhavan vibho kalajana pita chunchuhu chanchu pragrihya dadaratam sapadi sahajam sandrishtum sapadi sahajam sandrishtum vamritam khaluputanam vamritam khaluputanam sapadi sahajam sandrishtum sapadi sahajam sandrishtum vamritam khaluputanam vamritam khaluputanam anujamaghamapyagre anujamagam अप्यग्रे गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा अनुजमघमप्यग्रे अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा गत्वा प्रतीक्षितुमेव वा शमन निलयं याते शमन निलयं याते तस्मिन् बकेसु मनोगणे तस्मिन् बकेसु मनोगणे शमन निलयं याते शमन निलयं याते तस्मिन् बकेसु मनोगणे तस्मिन् बकेसु मनोगणे किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् वृन्दावनात् गृहमय्यथाः वृन्दावनात् गृहमय्यथाः किरति सुमनो वृन्दम् किरति सुमनो वृन्दम् वृन्दावनात् गृहमय्यथाः वृन्दावनात् गृहमय्यथाः सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनां सपदि सहज जाम संद्रष्टुम मारुताम खलु भूतना अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमन निलयं व्याते तस्मिन् बकेसु मनोगणे शमन निलयं व्याते तस्मिन् बकेसु मनोगणे किरति सुमनो वृन्दम् वृन्दावनात् गृहमय्यथाः किरति सुमनो वृन्दम् वृन्दावनात् गृहमय्यथाः सपदि सहजां सन्द्रष्टुम् वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमन निलयं याते तस्मिन् बगे सुमनो गणे किरति सुमनो वृन्दम् वृन्दावनात् गृहमय्यताः ललित मुरलीनादम् ललित मुरलीनादम् दूरानि शम्य वधूजनैः दूरानि शम्य वधूजनैः ललित मुरलीनादम् ललित मुरलीनादम् दूरानि शम्य वधूजनैः दूरानि शम्य वधूजनैः त्वरितमुपगम्यारात् त्वरितमुपगम्यारात् आरूढमो
ఆరుఢమోదముదీక్షితః ఆరుఢమోదముదీక్షితః త్వరితముపగమ్యారాత్ ఆరుఢమోదముదీక్షితః ఆరుఢమోదముదీక్షితః జనిత జననీ నంద జనిత జననీ నంద నంద సమీరణ మందిర నంద సమీరణ మందిర జనిత జననీ నంద జనిత జననీ నంద నంద సమీరణ మందిర నంద సమీరణ మందిర ప్రథిత వసతే శౌరే ప్రథిత వసతే శౌరే దూరీ కురుష్వ మామయాన్ దూరీ కురుష్వ మామయాన్ ప్రథిత వసతే శౌరే ప్రథిత వసతే శౌరే దూరీ కురుష్వ మామయాన్ దూరీ కురుష్వ మామయాన్ లలిత మురళీనాదం దూరా నిశమ్య వధూజనైహి లలిత మురళీనాదం దూరా నిశమ్య వధూజనైహి త్వరితముపగమ్యారాత్ ఆరుఢమోదముదీక్షితః త్వరితముపగమ్యారాత్ ఆరుఢమోదముదీక్షితః జనిత జననీ నంద నంద సమీరణ మందిర జనిత జననీ నంద నంద సమీరణ మందిర ప్రథిత వసతే శౌరే దూరీ కురుష్వ మామయాన్ వసతే శౌరే దూరీ కురుష్వ మామయాన్ లలిత మురళీనాదం దూరా నిశమ్య వధూజనైః త్వరితముపగమ్యారాత్ ఆరుఢమోదముదీక్షితః జనిత జననీ నంద నంద సమీరణ మందిర ప్రథిత వసతే శౌరే దూరీ కురుష్వ మామయాన్ నారాయణ అఖిల గురు భగవన్ నమస్తే.